महाशास्त्रे शास्त्रे ॐ महादेवाय ॐ महादेवसुताय नमः ॐ अव्ययाय नमः ॐ लोककर्त्रे नमः लोकभर्त्रे नमः ॐ लोकहर्त्रे नमः ॐ परात्पराय नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विने नमः तपस्विने ॐ भूतसैनिकाय मन्त्रवेदिने ॐ महावेदिने ॐ मारुदाय नमः जगदीश्वराय लोकाध्यक्षाय्यै ॐ श्रीमदे ॐ अप्रमेय नमः ॐ सिंहारूढाय नमः ॐ गजारूढाय नमः ॐ हयारूढाय नमः ॐ महेश्वराय नमः ॐ नानाशस्त्रधरा ॐ मनघाय नम ॐ नानाविद्याविशारदाय नम ओम नानारूपधराय नम ओम नाना वीराय नम षेविताय नमः ॐ भूदेशाय नमः ॐ भूदिदाय नम ॐ भृत्याय नमः ॐ भुजङ्गाभरणोज्ज्वलाय नमः क्षुद्धन्विने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ॐ महाप्रभवे नमः ॐ मायादेवीसुताय नमः य नम ॐ महनीयाय महागुणाय नमः ॐ महाशैवाय नम ॐ महारुद्राय नमः य नम ॐ विष्णुपूजकाय नम ॐ विघ्नेशाय वीरभद्रेशाय नम ॐ भैरवाय नमः षण्मुखप्रियाय नम ॐ मेरुशृङ्गसमासीनाय ॐ मुनिसङ्घनिषेविताय वेदाय नमः ॐ भद्राय नमः जगन्नाथाय नमः ॐ गणनाथाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महास्थिराय वेदशास्त्रे ॐ भूतशास्त्रे नमः ॐ भीमहासपराक्रमाय नम

य नित्याय नित्यतृप्ताय नम ॐ निराश्रयाय नम ॐ लोकाश्रयाय नमः णाधीशाय चतुष्षष्टिकलामयाय ॐ आत्मने नमः ॐ मल्लकासुरभञ्जनाय नमः ॐ दैत्यमथनाय नमः ॐ प्रकृतै नमः ॐ पुरुषोत्तमाय नमः ॐ कालज्ञानिने नमः महाज्ञानिने नमः ॐ कामदाय नमः ॐ कमलेक्षणाय ॐ कल्पवृक्षाय नमः ॐ महावृक्षाय नमः विद्यावृक्षाय ॐ विभूतिदाय नम ॐ संसारतापविच्छेत्रे नमः ॐ पशुलोकभयङ्कराय नम ॐगहन्द्रे नमः त्रे नमः ॐ परगर्वविभञ्जनाय नमः ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नीतिमते पापभञ्जनाय नमः पुष्कलापूर्णासंयुक्ताय नम ॐ परमात्मने नमः ॐ सदां गतै नमः ॐ मनन्तादित्यसङ्काशाय नमः ॐ सुब्रह्मण्यानुजाय नमः भक्तानुकम्बिने नमः ॐ देवेशाय नमः ॐ भगवते ॐ भक्तवल्सलाय नमः